हरिः ओम्। सुप्रभातं। नमांसि। स्वस्ति सर्वेभ्यः। 26.2। अब्दे जान्वरी मासस्य 22 दिनाङ्कः, कलियुगाब्दः 127.2। श्रीविश्वावसु नाम संवत्सरः, उत्तरायणं, शिशिरऋतुः, माघः मासः, सौरमानरीत्या मकरमासस्य नवमं दिनं, शुक्लपक्षः, तिथिः चतुर्थी, वासरः बृहस्पतिवासरः, नक्षत्रं शतभिषक्, योगः वरीयान्, करणं वणिक्, तदुपरि विष्टिः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः, दीनानुकम्पायुक्ताः, दानशीलाः, धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।